प्राचीनभगवद्गीता अथ सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य वर्तन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो योजत् श्रद्धस एव सः। यजन्ते सात्विका देवा अन्याक्षरक्षाक्षिराजसाः भूतप्रेतपिशाचांश्च यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तपस्तप्यन्ति यो जनाः ये जनाः दम्भाहंकारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतनं माञ्चैवान्तः शरीरस्थं तान् विद्वासुरनिश्चयास्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां वेदामिमं शृणु। आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्यः स्निग्धः स्थिरावृद्ध्या आहारः सात्विकप्रियाः कट्वं लावणतृष्ण तीक्ष्णा रुक्षपिदाहीनाः आहारराजस्येष्ट दुःखशोकमयाप्रदाः एतं यामं गतरसं पूति पुर्यशीतं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम्। अपलाकाङ्क्षभिर्यज्ञो विधिदष्टो युज्यते इष्टव्यमित्येव मनः समादाय सात्विका। अविस्सान्दाय तु फलं दम्भोर्धमसि चैव यत् युज्यते विद्धितं यज्ञं राजसञ्चलमध्रुवम्। विधिहीनमसृष्टानं मन्त्रहीनं दक्षिणम् श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवा द्विज गुरुप्राज्ञ पूजनं शौचमार्जवम् ब्रह्मचर्यमाहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यासनं चैव वाङ्मयं तप उच्यते। मनःप्रसाद संयत्तं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतः तपो मानसमुच्यते। श्रद्धाया परयोपेतं तपस्त्रिविधं स्मरेत् अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम्।
मूढाग्राहेणात्मानो यत्पीडया क्रियते तपः परशोच्चादनार्थं वा तत्तामस मुदाहृतं दातव्यामिति यद्दानं दीयतेनुपकारिणे देशकाले च पात्रे च तद्दानं सात्विकं श्रुतम् इत्युप्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते परिक्लिष्टं तः राजसम्मिति स्मृतम् आदेशकाले यद्दानमपात्रेभ्यश्च दीयते असत्कृतमवज्ञातम् अत्तामस मुदावृतम् ॐ तत्सदिति निर्देशो ब्राह्मणास्त्रिविधः स्मृतः ब्राह्मणा तेन वेदा च यज्ञा च विहिता पुरा तस्मादो मित्युदाहृत्य यज्ञदानापतक्रियः प्रवर्तन्ते विधानोक्तः सततं ब्रह्मवादिनम् तदित्येन विषन्दाय परं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तदा च प्रशस्ते कर्मणि तदा सच्चब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिसदिति चोच्यते कर्म चैव तददीयं सदित्येवाभिधीयते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धाया हुतं दत्तं तपस्तप्तं कृतं च यत् असदीयुच्यते पार्थ न च तत्प्रीत्य नो इहाः इति श्रीमद्भगवद्गीतायां सप्तदशोऽध्यायः।